ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಶ್ರೀ ಗಣೇಶಾಯ ನಮಃ. ಶ್ರೀಮಾತ್ರೇ ನಮಃ. ಓಂ ಕಾಮೇಶ್ವರ ಪ್ರಣಯಿನ್ಯೈ ನಮಃ. ಶ್ರೀಮದ್ದೇವಿ ಭಾಗವತ மகாபுராண மூல பாராயணம் ஸ்கந்தம் 1 அத்தியாயம் 17. சுகர் மிதிலைக்குச் செல்லல். ओं नमः चण्डिकायै सूत उवाच इत्युक्त्वा पितरं पुत्रः पादयो पतितशुकः बद्धाञ्जलिर्वाचेदं गन्तुकामो महामनाः आपृच्छे त्वां महाभागग्राह्यं ते वचनं मया विदेहान् द्रष्टुमिच्छामि पालिताञ्जनकेन तु विना दण्डं कथं राज्यं करोति जनकः किल धर्मेण वर्तते लोको दण्डश्चेन्न भवेद्यदि धर्मस्य कारणं दण्डो मन्वादि प्रहितः सदा स कथं वर्तते तात संशयोऽयं महान् मम। मम माता त्वयं वन्द्या तद्वद्भाति विचेष्टितं पृच्छामि त्वां महाभाग गच्छामि च परन्तप। सूत उवाच तं दृष्ट्वा गन्तुकामं च शुकं सत्यवती स्वतः आलिङ्ग्योवाच पुत्रं तं ज्ञानिनं निःस्पृहं दृढं। व्यासोवाच स्वस्त्यस्तु शुकदीर्घायुर्भव पुत्र महामते सत्यां वाचं प्रदत्त्वा मे गच्छ तात यथा सुखम् आगन्तव्यं पुनर्गत्वा ममाश्रममनुत्तमं न कुत्रापि च गन्तव्यं त्वया पुत्र कथञ्चन सुखं जीवामि पुत्राहं दृष्ट्वा ते मुखपङ्कजम् अपश्यद् दुःख दृष्ट्वा त्वं जनकं पुत्र सन्देहं विनिवर्त्य च अत्रागत्य सुखं तिष्ठ वेदाध्ययन तत्परः। सूत उवाच इत्युक्तसोऽभिवाद्यार्यां कृत्वा चैव प्रदक्षिणं चलितस्ततरासादीव धनुर्मुक्तशरो यथा सम्पश्यन् विविधान् देशां लोकां च वित्तधर्मिणान् वनानि पादपां चैव क्षेत्राणि फलितानि च तापसां स्तभ्यमानां च याजकान् तीक्षयान्वितान् योगाभ्यासरतान् योगी वानप्रस्थान् वनौकसः शैवान् पशुपदां चैव सौरान् शाक्तां च वैष्णवान् वीक्ष्य नानाविधान् धर्माज्ञ कामादि प्रविष्टो मिथिलां मध्ये पश्यन् सर्वर्धिमुत्तमां प्रजाश्च सुखिताः सर्वाः सदाचारासु संस्थिताः क्षत्रा निवारितस्तत्र कस्त्वमत्र समागतः किं ते कार्यं वदस्त्वेति पुष्टस्तेन चाब्रवीत् निःसृत्य नगरद्वाराः स्थितस्थाणुरिवाचलः विस्मितोतिह संस्तस्थौ वचो नोवाच किञ्चन प्रतिहार उवाच ब्रूहि मुकोऽसि किं ब्रह्मन् किमर्थं त्वमिहागतः चलनं च विना कार्यं न भवेदिति मे मतिः राजाज्ञया प्रवेष्टव्यं नगरेऽस्मिन् सदा द्विज अज्ञातकुलशील उवाच यदर्थम् आगतोऽस्म्यत्र तत्प्राप्तं वचनात् तव विदेहनगरं द्रष्टुं प्रवेशो यत्र दुर्लभः मोहोऽयं मम दुर्बुद्धेः समुल्लङ्घ्य गिरिद्वयं राजानं द्रष्टुकामोऽहं पर्यटन् समुपागतः वञ्चितोऽहं स्वयं पित्रा दूषणं कस्य दीयते भ्रामितोऽहं महाभागकर्मणा वा महीतले धनाशा पुरुषस्येह परिभ्रमणकारणं सा मे नास्ति तदप्यत्र सम्प्राप्तोऽस्मि प्रमात् किल विराशस्य सुखं नित्यं यदि मोहे न भज्यति निराशो क्व मेरुर्मिथिला क्वेयं पद्भ्यां च समुपागतः परिश्रमफलं किं मे वञ्चितो विधिना किल प्रारब्धं किल भोक्तव्यं शुभं वाप्ये यथा शुभम्
तद्वशे नित्यं कारये यत्येव सर्वथा न तीर्थं न च वेदोत्र यदर्थमिह मे श्रमः अप्रवेशपुरे जातो विदेहो नाम भूपतिः इत्युक्त्वा वीररामाशु मौनिभूतैव स्थितः ज्ञातो हि प्रतिहारेण ज्ञानी कश्चिद्विजोत्तमः सामपूर्वमुवाचासौ तं छत्ता संस्थितं मुनिं गच्छ भो यत्र ते कार्यं यथेष्टं द्विजसत्तम अपराधो मम ब्रह्मन् यन्निवारितवानहं तक्षन्तव्यं महाभागविमुक्तानां क्षमाबलं शुक उवाच किं तेऽत्र दूषणं क्षत्तः परतन्त्रोऽसि सर्वदा प्रभुकार्यं कप्रकर्तव्यं सेवकेन यथोचितं न भूपदूषणं चात्र यदहं रक्षितस्त्वया चोरशत्रुपरिज्ञानं कर्तव्यं सर्वथा बुधैः ममैव सर्वथा दोषो यदहं समुपागतः गमनं परगेहे यल्लघुताशयाश्च कारणं प्रतिहार उवाच किं सुखं द्विज किं दुःखं किं कार्यं शुभमिच्छत शत्रुर्हितर्क शुक उवाच द्वैविध्यं सर्वलोकेषु सर्वत्र द्विविधो जनः रागी चैव विरागी च तयोश्चित्तं द्विधा पुनः विरागी त्रिविधस्कामं ज्ञातो ज्ञातश्च मध्यमः रागी च द्विविधः प्रोक्तो मूर्खश्च चतुरस्तथा चातुर्यं द्विविधं प्रोक्तं शास्त्रजं मतिजं तथा मतिस्तु द्विविधा लोके युक्ता युक्तेति सर्वथा प्रतिहार उवाच यदुक्तं भवता विद्वन्नार्थज्ञोऽहं द्विजोत्तम तत्सर्वं विस्तरेणाद्य यथार्थं वद सत्तम शुक उवाच रागे यस्यास्ति संसारे कार्यस्तस्य सुखोपायः कर्तव्यं सुखसाधनं तस्याराति सविज्ञेयः सुखविघ्नं करोति यः सुखोत्पादयिता मित्रं रागयुक्तस्य सर्वदा चतुरो नैव मुह्येत मूर्खः सर्वत्र मुह्यति विरक्तस्य आत्मरक्तस्य सुखमेकान्तसेवनम् आत्मानुचिन्तनं चैव वेदान्तस्य स चिन्तनं दुःखं तदेतत् सर्वं हि संसारगतनाधिकं शत्रवो बहवस्तस्य विज्ञस्य शुभमिच्छतः कामक्रोधप्रमादश्च शत्रवो विविधा स्मृताः बन्धुसन्तोषये वास्य नान्योऽस्ति भुवनत्रये सूत उवाच तच्छ्रुत्वा वचनं तस्य मत्वा तं ज्ञानिनं द्विजं प्रवेशयामास कक्षां चाति मनोरमाम् नगरं वीक्षमाणः संस्त्रैविध्यजन संकुलं नानाविपणिद्रव्याढ्यं क्रयविक्रयकारकं रागद्वेषयुतं कामलोभमोहाकुलं तथा विवदत्सु जनाकीर्णं वसुपूर्णं महत्तरं पश्यन् स त्रिविधां लोकान् प्रासराद् राजमन्दिरं प्राप्तः परमतेजस्वी द्वितीयैव भास्करः निवारितश्च तत्रैव प्रतिहारेण काष्ठवत् तत्रैव स्थितो द्वारि मोक्षमेवानुचिन्तयन् छायायामादपे चैव समदर्शि महातपाः ध्यानं कृत्वा तदैकान्ते स्थितस्ताणुरिवाचलः तत्र दिव्यं मनोरम्यं पुष्पितं दिव्यपादपं तद्वनं दर्शयित्वा तु कृत्वा चातिथि सत्क्रियां वारमुख्यास्त्रियस्तत्र राजसेवा परायणाः गीतवादित्रकुशलाः कामशास्त्रविशारदाः ता आदिश्य च सेवार्थं शुकस्य मन्त्रिसत्तमः निर्गतसदनात् तस्मात् व्यासपुत्रस्थितस्तदा पूजितः परया भक्त्या ताभिस्त्रीभिर्यथा विधि देशकालोपपन्नेन नानान्नेनातितोषितः ततोऽन्तःपुरवासेन्यस्तस्यान्तःपुरकाननं रम्यं दर्शयामासुः अङ्गनाकाममोहिताः स युवा रूपवान् कान्तो मृदुभा
जितेन्द्रियं मुनिं मत्वा सर्वापर्यचरंस्तदा आरणेयस्तु शुद्धात्मा मातृभावमकल्पयत् आत्मा रामोजितक्रोधो न हृष्यति न तप्यति पश्यंस्तासां विकारां च स्वस्थ एव सदस्तिवान् तस्मै शय्यां सुरम्यां च ददुर्नार्य सुसंस्कृतां पराघ्यर्यास्तरणोपेदां नानोपस्करसंवृतां सकृत्वा पादशौचं च कुशपाणिरतन्द्रितः उपास्य पश्चिमां सन्ध्यां ध्यानमेवान्वपद्यत कयाममेकं सितो ध्याने सुष्वाप तदनन्तरं सुप्त्वा यामद्वयं तत्र चोदत्तिष्ठत्ततः शुकः पाश्चात्यं यामिनीयामं ध्यानमेवान्वपद्यत स्नात्वा प्रातःक्रिया कृत्वा पुनरास्ते समाहितः इति श्रीमद्देवी भागवत महापुराणे अष्टादशसाहस्र्यां संहितायां प्रथमस्कन्धे शुकस्य राजमन्दिरप्रवेशवर्णनं नाम सप्तदशोऽध्यायः। ओं श्री जगदम्बार्पणमस्तु।